ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतं सुस्वागतं शुभाभिनन्दनं च। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय वैशेषिक विभागे सहाचार्य रूपेण कार्यरतो अस्मि। मत्कृते निर्धारित विषय वर्तते माधवाचार्य कृत सर्वदर्शन संग्रह ग्रंथांतर्गत अख्यपाद दर्शनम। तत्र पूर्वम अस्माभिः प्रमाणादि नवपदार्थानां विचारः कृतः। अवशिष्टाः पदार्थाः सन्ति बाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानि। इमे ये सप्त पदार्थाः सन्ति तेषां सप्त पदार्थानाम् अत्र उपस्थापनं क्रियते। तत्र कथा न्यायशास्त्रे तिस्र भवन्ति। बाद जल्प वितंडा भेदात् तत्र बाधकथाया स्वरूपं भवति, अर्थात सामान्यतया इदं वक्तुं शक्यते बाधादि अन्यतमत्वं कथात्वं। यद्यपि शास्त्रांतरेषु कथायाः दैविध्यम् उपलभ्यते, विजिगीषु कथा वीतरागी कथा, तथापि न्यायसूत्रे बाधजल्प वितंडाभेदेन पदार्थत्रयस्य परिगणनात् कथाया त्रिविधत्वम् अत्र आपद्यते। अतः न्यायदर्शने तिस्रा कथा सन्ति। तासु कथासु बाधकथाया लक्षणं भवति तत्त्वबुभुत्सो कथाबाधः। तत्त्वबोधेन इच्छया या कथा प्रवर्तते सा कथा बाधकथा। एवंच यत्र परपक्षस्य खंडनं स्वपक्षस्य स्थापनं भवति तादृशी कथा जल्पकथा भवति। परपक्षखंडन पुरस्सरं स्वपक्षस्थापनं भवति जल्पकथा। एवंच यत्र परपक्षमपि निराकृतं विद्यते परंतु स्वपक्षस्य स्थापनं न विद्यते, अर्थात समेषां मतानां खंडनं विद्यते परंतु स्वमतं तत्र नैव प्रस्तूयते, एतादृशी कथा तु वितंडा कथा भवति। स्वपक्षस्थापनाहीनो वितंडा। परंतु सूत्रकारैः यद् उद्घोषितं सूत्रमुखेन तत् मनसि निधाय अत्र किंचित् उपस्थाप्यते। तत्र कथा त्रिविधा भवति। बाधजल्प वितंडाभेदात् सूत्रकारैः बाधकथा निरूपणावसरे इत्थं सूत्रं निर्दिष्टं प्रमाण तर्क साधनोपालंब सिद्धांताविरुद्ध पंचावयवोपपन्नः पक्ष प्रतिपक्ष परिग्रहो बाधः। यथोक्तोपपन्नात् छल जाति निग्रहस्थान साधनोपालंब जल्पः स प्रतिपक्षस्थापनाहीनो वितंडा इति सूत्रत्रयेन सूत्रकारैः अख्यपादैः त्रिविधायाः कथायाः स्वरूपम् अत्र प्रतिपादितं। तस्य अयमेव आशयः। कथा त्रिविधा भवन्ति। बाधजल्प वितंडा चेति कथा नाम वादी प्रतिवादिनो पक्ष प्रतिपक्ष परिग्रह तत्त्वनिर्णय फलकः कथा विशेषः बाधो भवति। विजय फलकः कथा विशेषो जल्पः स्वपक्षस्थापनाहीनः परपक्ष विदलन मात्रावसानः कथा विशेषा वितंडा। तदनन्तरं तु बाधजल्प वितंडा पदार्थानन्तरं तु त्रयोदश पदार्थ रूपेण तत्र हेत्वाभासस्य उल्लेखः सूत्रकारैः कृतः। तमेव हेत्वाभास पदार्थं मनसि निधाय पुनः
हेत्वाभासस्य भेदमुखेन स्वरूपम् उपस्थापयति अत्र सूत्रकारः महर्षि गौतमः। सभ्यविचार विरुद्ध प्रकरण सम साध्य समातीत काला हेत्वाभासः असाधको हेतुत्वेन अभिमतो हेत्वाभासः स पंचविधः सभ्यविचार विरुद्ध प्रकरण सम साध्य सम अतीत काल इति तत्र माधवाचार्याणाम् आशयः। सभ्यविचारस्तावत् अनैकान्तिकः सभ्यविचारः इति सूत्रकारैः उद्घोषितं तमेव अर्थं मनसि निधाय पुनः विवृणोति माधवाचार्य सर्वदर्शन संग्रहे। व्यभिचारेण सहितो हेतुः सभ्यविचारः व्यभिचारश्च साध्याभाववृत्तित्वं यथा अयोगलकं धूमवद् वह्ने इत्यत्र धूमाभाववति अयोगलके वर्तते वह्निः अतो वह्नि हेतुः सभ्यविचारः। विरुद्धः सिद्धान्तम् अभ्युपेत्य तद्विरोधी विरुद्धः इति सूत्रकारैः उद्घोषितं तं विवृणोति सर्वदर्शन संग्रहकारः। साध्याभाव व्याप्ते हेतु विरुद्धः यथा हृदो वह्निमान् जलादित्यत्र हेतुः जलं वन्यभावेन व्याप्तं यत्र तत्र जलं नदीसागरादौ तत्र तत्र वन्यभाव इति व्याप्ति वर्तते अतो जलं विरुद्धं भवति। प्रकरणसमः तत्र इदम् अवधार्यं प्रकरणसमपदेन सत्प्रतिपक्षितस्य ग्रहणं भवति तस्य सूत्रमुखेन लक्षणं निर्दिशति सूत्रकारः। यस्मात् प्रकरणचिन्ता स निर्णयार्थम् अपदिष्टः प्रकरणसमः यस्य साध्याभावसाधकं हेत्वन्तरमस्ति स प्रकरणसमः इति तर्कसंग्रहादौ सत्प्रतिपक्षस्य लक्षणम् उल्लिखितं विद्यते। अस्य सत्प्रतिपक्षेत्यपि संज्ञा यथा शब्दः अनित्यः श्रावणत्वात् शब्दो अनित्यः कृतकत्वादिति। अत्र प्रथमहेतोः श्रावणत्वस्य साध्यं नित्यत्वं तदभावं साधयितुं हेत्वन्तरं कृतकत्वरूपं वर्तते अतः प्रथमहेतु श्रावणत्वं प्रकरणसमो भवति। सन् वर्तते प्रतिपक्ष प्रतिहेतु यस्येति व्युत्पत्त्या प्रकरणसमो हेतुः सत्प्रतिपक्ष इति उच्यते। प्रकरणं प्रक्रिया विचारः तस्मिन् प्रस्तुते किंचित् अर्थसाधनार्थं हेतौ प्रदर्शिते सति हेतोः निर्णायकत्वेन सद्य एव प्रकरणं समाप्यते। अयं सत्प्रतिपक्ष हेतुस्तु प्रकरण समापनक्षमो न भवति अपितु पूर्ववत् प्रकरणं प्रवर्तयति। अतः प्रकरणं समं निर्विशेषम् असमाप्तं येन असौ हेतुः प्रकरणसमः इति उच्यते। साध्यसमः इत्वाभासः साध्या अविशिष्ट साध्यत्वात् साध्यसमः साध्यमिव पक्षे असिद्धो हेतुः साध्यसमः अस्य असिद्ध इति संज्ञान्तरं यथा शब्दो गुणः चाक्षुषत्वादिति। अत्र हेतुः चाक्षुषत्वं तच्च चक्षुर्जन्य प्रत्यक्ष विषयत्वं पक्षे शब्दे नास्ति शब्दस्यैव श्रवणेनैव प्रत्यक्ष संभवात्। सिद्धो हि हेतुः असिद्धं साध्यं साधयति असिद्धश्चेत् हेतुः साध्येन समः इति साध्यं साधयितुं न प्रभवति। अतीतकालः यस्य नामान्तरं विद्यते बाधितः कालात्ययापदिष्टः कालातीतः इति सूत्रमुखेन कालातीतहेत्वाभासस्य लक्षणं सूत्रकारैः निर्दिष्टं। तस्य विवरणं प्रस्तौति माधवाचार्यः। यस्य साध्याभाव प्रमाणान्तरेण निश्चितः स अतीतकालः अयमेव बाधित इत्युच्यते। यथा अग्निः अनुष्णः द्रव्यत्वात् इति। अत्र साध्यम् अनुष्णत्वं तस्य अभावः प्रत्यक्ष प्रमाणेनैव अग्नौ निश्चितः। हेतुवाक्यश्रवणात् प्राक् अग्निः अनुष्ण इति प्रतिज्ञावाक्यश्रवणमात्रेण साध्याभावनिश्चय जननात् साध्यसन्देहो न भवति। अतः हेतुवाक्यप्रयोगस्य आवश्यकता न भवति। यावता कालेन साध्यं सन्धिज्यते तावानेव हेतुप्रयोगस्य कालः स च अतीतः तथा च अतीतकालजस्येति व्युत्पत्त्या अतीतकाले इति व्यपदेशः अस्य हेतोः भवति। तत्र इदमपि अवधातव्यं सभ्यविचार अनेकान्तिको भवति स च साधारण साधारण अनुपसंहारिभेदात् त्रिविधो भवति। प्रकरणसमः सत्प्रतिपक्षो भवति साध्यसमः असिद्धो भवति स च
त्रिविधः आश्रयासिद्ध स्वरूपासिद्ध व्याप्यत्वासिद्ध भेदात् अतीतकालः बाधितकालात्तया पदिष्ट इति शब्देनापि अतीतकालस्य प्रयोगः न्यायशास्त्रे दृश्यते। चतुर्दश पदार्थ भवति छलं। तस्य छलस्य स्वरूपं प्रकाशयति सूत्रकारः सूत्रमुखेन। वचनविघातो अर्थविकल्पोपपत्त्यात् छलं तत्त्रिविधं वाक्छलं सामान्यछलं उपचारछलं चेति। अविशेषाभिहिते अर्थे वक्तु अभिप्रायाद अर्थांतरकल्पना वाक्छलं। संभवतो अर्थस्य अतिसामान्य योगात् असंभूतार्थकल्पना सामान्यछलं। धर्म विकल्प निर्देशे अर्थ सद्भाव प्रतिषेध उपचारच्छलम् इति छल पदार्थस्य यत्रैविध्यम अर्थात वाक्छल सामान्यछल उपचारछल भेदात् यत्रैविध्यम विद्यते तेषां स्वरूपमपि सूत्रमुखेन सूत्रकारे अत्र निर्दिष्टम्। सूत्रकाराभिमतं मतम् अंगीकृत्य तत्र पुनः विवृणोति सर्वदर्शन संग्रहे माधवाचार्यः। शब्दवृत्तिव्यत्ययेन प्रतिषेध हेतुः छलं तत्त्रिविधम् अभिधावृत्तिव्यत्ययेन प्रतिषेधः तात्पर्यवृत्तिव्यत्ययेन प्रतिषेधः उपचारवृत्तिव्यत्ययेन प्रतिषेधः इति। पदार्थस्मरणानुकूल पदपदार्थयोः संबंधा वृत्ति अभिधीयते। सा च वृत्ति द्विविधा शक्तिलक्षणा चेति। मुख्य पदपदार्थयोः संबंधा शक्तिः यथा गोपदस्य गवा संबंधा शक्तिः। शक्तिरेव अभिधा इति उच्यते। पदपदार्थयोः गौणसंबंधः लक्षणः यथा गंगायां घोष इत्यत्र गंगापदस्य तीरेण सा लक्षणा लक्षणैव उपचार इति उच्यते। शाब्दबोधे वृत्तिज्ञानं तात्पर्यज्ञानं च कारणम् एकं शक्यार्थं बोधयितुं प्रयुक्तस्य नानार्थकस्य पदस्य अन्यं शक्यार्थम् आदाय दूषणमिति प्रथमं छलं भवति। एकेन तात्पर्येण प्रयुक्तस्य वाक्यस्य तात्पर्यानन्तरम् आदाय दूषणमिति द्वितीयं छलं भवति। लक्ष्यार्थं बोधयितुं प्रयुक्तस्य पदस्य शक्यार्थमादाय दूषणमिति तृतीयं छलं भवति। आद्यो यथा अर्थात तत्र वाक्छलस्य स्वरूपं प्रस्तौति ग्रंथकारः। केनचित् पुरुषेण आगतः नवकम्बलोऽयं देवदत्त इति नूतनार्थाभिप्रायेण नवशब्दे प्रयुक्ते सति छलवादी अपरपुरुषः नवशब्दस्य नवत्वसंख्यार्थे व्यत्ययेन शक्तिं मत्वा कुतो अस्य दरिद्रस्य नवकम्बलः यस्य एकोऽपि दुर्लभः इति पूर्वोक्तवाक्यं प्रतिषेधति। द्वितीयं छलं तु अर्थात सामान्य छलं तु केनचित् पुरुषेण ब्राह्मणे विद्याया संभव इति तात्पर्येण ब्राह्मणे विद्या इति वाक्ये प्रयुक्ते छलवादी अन्य पुरुषः तद्वाक्यस्य ब्राह्मणे नियमेन विद्या भवति इति तात्पर्यं मत्वा मूर्खापि दृश्यन्ते ब्राह्मणा इति वदन् तद्वाक्यं प्रतिषेधति। तृतीयं छलं तावत् अर्थात उपचार छलं कश्चन पुरुषः मंचपदात् लक्षणया मंचस्थ पुरुषं बुबोधयिषुः मंचः क्रोशन्ति इति वाक्यं प्रयुङ्क्ते। तच्छ्रुत्वा छलवादी अन्यः कश्चित् पुरुषः मंचपदस्य शक्यार्थं मंचं गृह्णानः तदुक्तिं प्रतिषेधति। कथं काष्ठमया अचेतना मंचाः क्रोशन्ति इति। तदनन्तरं तु पंचदश पदार्थो भवति जाति पदार्थः। जाति पदार्थस्य भेदम् उपपादयति स्वयं सूत्रकारः पंचम अध्यायस्य प्रथमान्निके। तथा च सूत्रं साधर्म्य वैधर्म्यो उत्कर्ष अपकर्ष वर्ण्य विकल्प साध्य प्राप्ति अप्राप्ति प्रसंग प्रतिदृष्टान्तानुत्पत्ति संशय प्रकरणा हेत्वर्थापत्य विशेषोपपत्ति उपलब्धि अनुपलब्धि नित्यानित्य कार्य समाह। तमेव सूत्रकारं मतम् अभिप्रेत्य पुनः प्रस्तौति माधवाचार्यः। असदुत्तरं जातिः सा जाति चतुर्विंशति विधा। साधर्म्य समा वैधर्म्य समा उत्कर्ष समा वर्ण्य समा अवर्ण्य समा साध्य समा प्राप्ति समा अप्राप्ति समा
प्रसंग समा, प्रतिदृष्टांत समा, अनुत्पत्ति समा, संशय समा, प्रकरण समा, हेतु समा, अर्थापत्ति समा, अविशेष समा, उपपत्ति समा, उपलब्धि समा, अनुपलब्धि समा, नित्य समा, अनित्य समा, कार्य समा इति। तत्र साधर्म्य समायः स्वरूपं प्रस्तौति सूत्रकारः पंचमाध्यायस्य प्रथमान्निके। साधर्म्य वैधर्म्याभ्याम उपसंहारे तद्धर्म विपर्ययोपपत्ते साधर्म्य वैधर्म्य समौ। साधर्म्येन प्रत्यवस्थानं साधर्म्य समाजाति। यथा शब्दो अनित्यः कृतकत्वात् घटवत् इति वाक्ये प्रयुक्ते सति शब्द अमृतत्वेन रूपेण आकाशधर्मा भवति। अतः शब्द आकाशवदि नित्यः कुतो न इति उत्तरम्। अत्र मूर्तत्वं नाम क्रियाश्रयत्वम्, अमूर्तत्वं क्रियाशून्यत्वम् आकाशे शब्देऽपि अस्ति इति। वैधर्म्य समा, वैधर्म्येन प्रत्यवस्थानं वैधर्म्य समा जातिः। यथा शब्दो नित्याकृतकत्वात् घटवत् इति वाक्ये प्रयुक्ते दृष्टान्तो घटः मूर्तः, शब्दस्तु अमूर्तः, तथा च शब्दस्य घटेन वैधर्म्यात् घटस्य अनित्यत्वेपि शब्दस्य नित्यत्वमेव स्यात् इति उत्तरम्। तृतीया जाति उत्कर्ष समा। साध्य दृष्टान्तयोः धर्म विकल्पात् उभय साध्यत्वाच्च उत्कर्ष अपकर्ष वर्ण्य अवर्ण्य विकल्प साध्य समाः। धर्मांतरस्य उत्कर्षापादनम् उत्कर्ष समा जातिः। यथा शब्दो अनित्या कृतकत्वात् घटवत् इति वाक्ये प्रयुक्ते घटवत् शब्द अनित्य चेत् घटवत् मूर्तोऽपि भवतु इति मूर्तत्व रूप धर्मस्य शब्दे उत्कर्षापादनम् अपकर्ष समा। धर्मांतरस्य अपकर्षापादनम् अपकर्ष समा। यथा शब्दो अनित्या कृतकत्वात् घटवत् इति वाक्ये प्रयुक्ते घटवदेव शब्दः श्रावणत्व शून्यो भवतु इत्य आपादनम्। वर्ण्य समा। वर्ण्यस्य स्थापनीयस्य दृष्टान्त धर्मस्य पक्षे साधकम् उत्तरं वर्ण्य समाजातिः। तज्जथा आत्मा सक्रिय क्रिया हेतु गुणवत्वात् लोष्टवत्। क्रिया हेतु गुणश्च अत्र वायु संयोगादिः इति अभिहिते सति कश्चिदाह आत्मनोपि लोष्टवत् क्रियावत्वे लोष्टवत् नोदनादि संयोगवत्वम् अपि स्यात्। अवर्ण्य समा। साध्य हेतोः पक्षे तुल्यता साधनम् अवर्ण्य समा। यथा आत्मा सक्रियः क्रिया हेतु गुणवत्वात् लोष्टवत् इति वादिना अभिहिते सति कश्चिदाह लोष्टादिगतः क्रिया हेतु गुणः नोदनादि पक्षे आत्मनि असिद्धः। यथा तेन असिद्धेन क्रिया हेतु गुणेन आत्मनि क्रियावत्वं साध्यते तथा असिद्धेन क्रियावत्वेन क्रिया हेतु गुणवत्वं कुतो न साध्यते। विकल्प समा। दृष्टांत विकल्पं प्रदर्श्य द्राष्टान्तिक विकल्प प्रदर्शनम विकल्प समाजातिः। तज्जथा आत्मा सक्रियः क्रिया हेतु गुणवत्वात् लोष्टवत् इति वादिनोक्ते अनुमाने कश्चिदाह क्रिया हेतु गुणवत् किंचित क्रियावत् यथा लोष्टादि किंचित क्रियाशून्यं यथा आत्मा इति। साध्य समा। दृष्टान्तस्य पक्षतुल्यता कथनं साध्य समाजातिः। यथा आत्मा सक्रियः क्रिया हेतु गुणवत्वात् लोष्टवत् इत्यनुमाने प्रयुक्ते कश्चिदाह यथा लोष्टः तथा आत्मा इति। त्वया यदुच्यते तदा यथा आत्मा तथा लोष्ट इति अपि आयातम् तथा च आत्मवत् लोष्टोपि नित्यः स्यादिति। प्राप्ति समा। प्राप्य साध्यम अप्राप्य वा हेतोः प्राप्त्या अविशिष्टत्वाच्च प्राप्त्य प्राप्ति समौ। प्राप्त्या प्रत्यवस्थानं प्राप्ति समाजातिः। प्राप्तिश्च साध्य हेतोः सामानाधिकरण्यम्। यथा आत्मा सक्रियः क्रिया हेतु गुणवत्वादिति अनुमाने प्रयुक्ते क्रिया हेतु गुणवत्वेनैव किमिति क्रियावत्वं साध्यते क्रियावत्वेन क्रिया हेतु गुणवत्वं किं न साध्यते इति प्रत्यवस्थानम्। अप्राप्ति समा। अप्राप्त्या प्रत्यवस्थानम् अप्राप्ति समाजातिः। अप्राप्ति असिद्धि तज्जथा आत्मा सक्रियः क्रिया हेतु गुणवत्वात् इत्यनुमान प्रयोगे सति कश्चिद आह क्रिया हेतु गुणस्य नोदनादे पक्षे आत्मनि असिद्धत्वात् तेनैव हेतुना सर्वसाधन संभवात् सएव हेतुः साध्याभावमपि किमिति न साधयेत् इति। प्रसंग समा। दृष्टान्तस्य करणानपदेशात् प्रत्यवस्थानाच्च प्रतिदृष्टान्तेन प्रसंग प्रतिदृष्टान्त समौ। साधन परंपरा विषयकः प्रश्नः। यथा
शब्दो अनित्यः कृतकत्वात् घटवत् इति उक्ते शब्दस्य कृतकत्वे किं साधनम् इति प्रश्नः। तत्र साधने प्रदर्शिते तत्र पुनः किं साधनम् इति अनवस्थित प्रश्न परंपरा प्रतिदृष्टांत समा दृष्टांतांतरेण साध्याभाव साधनम प्रतिदृष्टांत समा यथा आत्मा सक्रियः क्रिया हेतु गुणवत्वात् लोष्टवत् इति उक्ते सति क्रिया हेतु गुणवत् आकाशम निष्क्रियं दृष्टमिति तेन आकाश दृष्टान्तेन तेनैव क्रिया हेतु गुणवत्वेन हेतुना क्रिया शून्यत्वस्य साधनम अनुत्पत्ति समा प्रागुत्पत्ते करणाभावात् अनुत्पत्ति समः अनुत्पत्त्या दोषोद्भावनम तज्जथा शब्द अनित्यः प्रयत्नानुविधायित्वात् घटवत् इति अनुमाने प्रयुक्ते कश्चिद् आह शब्दस्य उत्पत्ते पूर्वं तत्र हेतो अभावात् तत्र अनित्यत्व रूप साध्यं न सिद्ध्यति अतो नित्यत्वमिति संशय समा सामान्य दृष्टान्तयो इंद्रियकत्वे समाने नित्यानित्य साधर्म्यात् संशय समः उभय साधारण धर्म प्रदर्शन पूर्वकम साध्य संशयस्य उद्भावनम यदा शब्दः अनित्यः कृतकत्वात् घटवत् इति उक्ते शब्दे कृतकत्वेन रूपेण अनित्य घट साधर्म्यम श्रावणत्वेन रूपेण नित्य शब्दत्व जाति साधर्म्यं च वर्तते अतः शब्दः अनित्य उत नित्य इति संशयोत्थापनम प्रकरण समः उभय साधर्म्यात् प्रक्रिया सिद्धे प्रकरण समः बादिनोक्त हेतु साध्याभाव साधक हेत्वंतरस्य उद्भावनम यथा हृदः वह्निमान् धूमात् इति बादिनोक्ते सति हृदो न वह्निमान् जलात् इत्यभिधानम अहेतु समा त्रैकाल्या सिद्धे हेतु अहेतु समः कालत्रयेपि हेतुत्वा संभवेन अहेतुत्व कथनम तज्जथा हेतु किम साध्यात् पूर्वकालिका उत उत्तरकालिका उत समकालिकः आद्ये हेतुकाले साध्यस्य अभावात् हेतु अविद्यमान साध्यं कथम साधेत द्वितीये हेतु साध्य पूर्वभावित्व विरहात् साधनत्वं न स्यात् तृतीये सभ्येतर गोविषाणयोरिव एककालीनत्वाविशेषात् किं साध्यं किं साधनम् इत्यत्र नियामकाभावः अर्थापत्ति समा अर्थापत्तितः प्रतिपक्ष सिद्धे अर्थापत्ति समः अर्थापत्ति सिद्ध हेतुना साध्याभावोद्भावनम अर्थापत्यत्र अर्थापत्याभासः यथा शब्दो अनित्यः कृतकत्वात् घटवत् इति उक्ते सति शब्दस्य स्पर्शवद्भिन्नत्वं विना द्रव्यत्वम् अनुपपन्नम् इति अन्यथा अनुपपत्या सिद्धं स्पर्शवद्भिन्नत्वम् आदाय आकाशवत् नित्यत्वं शब्दस्य सिद्ध्येत् इति कथनम् अविशेष समा एक धर्मोपपत्ते अविशेषे सर्वाविशेष प्रसंगात् सद्भावोपपत्ते अविशेष समः सर्वाविशेषोद्भावनम यथा शब्दो नित्यः कृतकत्वात् घटवद् इत्युक्ते सति प्रमेयत्वेन रूपेण घटसाधर्म्यं सर्वत्र वर्तते अतः सर्वम् अनित्यं स्यात् इति कथनम् उपपत्ति समा उभय कारणोपपत्ते उपपत्ति समः उभय पक्ष साधर्म्येन साधनो उपपत्ति कथनम यथा शब्दो नित्या कृतकत्वात् इत्यत्र यदि अनित्यत्व साधकं कृतकत्वम् उपपद्यते इति शब्दस्य अनित्यत्वं तदा नित्यत्व साधकं स्पर्शवद्भिन्नत्वमपि उपपद्यत इति नित्यत्वमपि शब्दस्य किं न स्यात् इति कथनम् उपलब्धि समा निर्दिष्ट कारणाभावे अपि उपलम्भात् उपलब्धि समः बाध्युपदर्शित साधनाभावे अपि साध्यस्य उपलब्धि कथनम् यथा शब्दः अनित्यः प्रयत्नानुविधायित्वात् घटवद् इत्यत्र प्रयत्नं विनापि वायुनोदनवशात् वृक्षशाखा भंगजन्यस्य शब्दस्य उपलब्धेः अनित्यत्वं सिद्ध्यति इति कथनम् अनुपलब्धि समा तदनुपलब्धे अनुपलम्बात् अभावसिद्धौ तद्विपरीतोपपत्ते अनुपलब्धि समः बादिना कस्यचित् पदार्थस्य अनुपलब्धिवशात् अस्वीकारे अनुपलब्धिवशादेव बाध्यभिमत यत्किंचित् पदार्थाभाव साधनं तज्जथा कश्चिदाह यथा पृथिव्यान्तर्निहितस्यापि जलादे आवरणवशात् अनुपलब्धि यथा उच्चारणात् पूर्वं शब्दस्य विद्यमानस्यापि आवरणवशात् अनुपलब्धि इति एतच्च बाधि दूषयति यदि आवरणवशात् शब्दो नोपलभ्यते तदा जलाद्यावरणम् इव शब्दावरणमपि उपलभ्येत अत्र उत्तरम विधीयते यदि भवता अनुपलब्धिवशात् शब्दस्य आवरणं नाभ्युपेयते तदा अनुपलब्धेरपि उपलब्ध्यभावेन आवरणाभावा सिद्धौ आवरणसिद्धीति नित्यसमा
नित्यम अनित्य भावाद अनित्ये नित्यत्वोपपत्ते नित्य समः धर्मस्य नित्यत्वानित्यत्व विकल्पाद धर्मिणो नित्यत्व साधनम तज्जथा शब्दो अनित्यः कृतकत्वाद इति उक्ते सति शब्दे अनित्यत्व रूपो धर्मः नित्यः उत अनित्यः नित्यश्चेत धर्मिणं विना धर्मस्य स्थित्य असंभवात् धर्मिणः शब्दस्यापि नित्यत्वम् आयाति अनित्यत्वमिति धर्म अनित्यश्चेत अपगते अनित्यत्वे शब्दस्य नित्यत्वम् एव अर्थतः सिद्ध्यति इति प्रतिपादनम् अनित्य समा साधर्म्यात् तुल्य धर्मोपपत्ते सर्वानित्यत्व प्रसंगात् अनित्य समः अनित्य दृष्टांत साधर्म्यात् सर्वानित्यत्वोद्भावनम् यथा शब्दो अनित्यः कृतकत्वात् घटवद् इत्यत्र प्रमेयत्वेन रूपेण घट साधर्म्यं सर्वत्र वर्तते अतः सर्वं घटवद् अनित्यं स्यात् इति आपादनम् कार्यसमा प्रयत्न कार्यानेकत्वात् कार्यसमा अन्य कार्येनापि बाध्युक्त हेतुः संभवाभिधानं कार्यसमा जातिः यथा शब्दः अनित्यः प्रयत्नानुविधायित्वात् घटवद् इति उक्ते सति घटस्य स्वरूपोत्पत्तौ प्रयत्नानुविधायित्वं दृश्यते एवं जलस्य आवरक निवृत्तौ प्रयत्नानुविधायित्वं दृश्यते तथा च शब्दे आवरक निवृत्ति रूप कार्यान्तरेण प्रयत्नानुविधायित्व रूप हेतुः संभवति इति नित्यत्वमेव शब्दस्य इत्यभिधानं निग्रहस्थानं पराजय निमित्तं निग्रहस्थानं तच्च द्वाविंशति विधं प्रतिज्ञाहानिः प्रतिज्ञान्तरं प्रतिज्ञाविरोधा प्रतिज्ञासन्यासः हेत्वन्तरम् अर्थान्तरं निरर्थकम् अभिज्ञातार्थकम् अप्राप्तकालं न्यूनम् अधिकं पुनरुक्तम् अननुभासनम् अज्ञानम् अप्रतिभा विक्षेपः मतानुज्ञा पर्यनुजोज्योपेक्षणं निरनुजोज्या अनुयोगः अपसिद्धान्तः हेत्वाभास इति तथा च सूत्रम प्रतिज्ञाहानि प्रतिज्ञान्तरम प्रतिज्ञाविरोधा प्रतिज्ञासन्यासो हेत्वन्तरम अर्थान्तरम निरर्थकम अभिज्ञातार्थकम अपार्थकम अप्राप्तकालम न्यूनम अधिकम पुनरुक्तम अननुभासनम अज्ञानम अप्रतिभा विक्षेपो मतानुज्ञा पर्यनुजोज्योपेक्षणम निरनुजोज्यानुयोग अपसिद्धान्तो हेत्वाभासाश्च निग्रहस्थानानीति पंचमाध्यायस्य द्वितीय आन्निके निग्रहस्थानस्य भेदः प्रदर्शितः सूत्रकारैः तत्र प्रथमं निग्रहस्थानं भवति प्रतिज्ञाहानिः तस्य स्वरूपं प्रकाशयति सूत्रकारैः प्रतिदृष्टान्तधर्मस्य अनुज्ञा स्वदृष्टान्ते प्रतिज्ञाहानिः अर्थात विशिष्य प्रतिज्ञातस्य पक्षादे परित्याग प्रतिज्ञाहानि तद्यथा बादिना शब्द अनित्य इंद्रियकत्वात् इति प्रतिज्ञोत्तरं सामान्यम इंद्रियकम अपि नित्यं दृश्यते इति अन्येन दूषणे कृते सति अस्तु तर्हि शब्दो नित्य इति बादिना अभिधानम् प्रतिज्ञान्तरं प्रतिज्ञातार्थ प्रतिषेधे धर्म विकल्पात् तदर्थ निर्देशा प्रतिज्ञान्तरं परोक्त दोषोद्दिधीर्षया पूर्वानुक्त विशेषण विशिष्टतया प्रतिज्ञातार्थ कथनं प्रतिज्ञान्तरम् तज्जथा शब्दः अनित्यः कृतकत्वात् इत्यनुमाने शब्दस्य ध्वन्यात्मकस्य अनित्यत्वं सिद्धम् एवात सिद्ध साधनमिति दूषणे कृते वर्णात्मक शब्द अनित्यः कृतकत्वात् इत्यभिधानं प्रतिज्ञाविरोधः प्रतिज्ञाहेत्वोर्विरोधः प्रतिज्ञाविरोधः स्वक्त साध्यादि विरुद्ध हेत्वादि कथनं प्रतिज्ञाविरोधः यथा द्रव्यं गुणव्यतिरिक्तं गुणव्यतिरिक्तत्वाभावादिति प्रतिज्ञासन्यासः पक्ष प्रतिषेधे प्रतिज्ञातार्थापनयनं प्रतिज्ञासन्यासः स्वक्त साध्यादे परेण दूषणे कृते तत्साध्यादे अपलापः प्रतिज्ञासन्यासः तद्यथा शब्दो अनित्य इंद्रियकत्वादिति प्रतिज्ञोत्तरं सामान्यम इंद्रियकमपि नित्यं दृश्यते इति दूषणे कृते शब्दो अनित्य इति कः नाहम अब्रवम् इति कथनं हेत्वन्तरम् अविशेषोक्ते हेतौ प्रतिसिद्धे विशेषमिच्छतो हेत्वन्तरं पूर्वोक्त हेतुतावच्छेदकातिरिक्त हेतुतावच्छेदक विशिष्ट हेतु कथनं हेत्वन्तरं तज्जथा शब्दः अनित्यः बाह्येन्द्रिय प्रत्यक्ष विषयत्वात् इति बादिनोक्तानुमाने सामान्य व्यभिचार इति परेण दूषणे आपादिते सति शब्दः अनित्य सामान्यवत्वे सति बाह्येन्द्रियजन्य प्रत्यक्ष विषयत्वात् इत्यभिधानम् अर्थान्तरं प्रकृताद् अर्थात् अप्रतिसंबद्धार्थम
अर्थांतरम प्रकृतानाकांक्षिताभिधानम अर्थांतरम तज्जथा पर्वतो वन्यमान धूमात् इति परोक्ते सति हिनोते तुन प्रत्यय इत्यादीना हेतु शब्द निर्वचनोक्ति निरर्थकम वर्णक्रम निर्देशवद निरर्थकम अवाचक पद प्रयोग निरर्थकम तज्जथा क च ट त प अनित्य ख फ छ ठ तत्वात् जबगढ़ दशवत् इति वाक्य प्रयोग अभिज्ञातार्थम परिषद प्रतिवादिभ्याम त्रि अभिहितमपि अभिज्ञातम अभिज्ञातार्थम अवाचक वाक्य प्रयोग अभिज्ञातार्थम तज्जथा भूस्तनम हीम भेषजवत् इत्यादि कथनम अपार्थकम पूर्वापर्यायोगाद अप्रतिसंबद्धार्थम अपार्थकम अभिमत वाक्यार्थ बोधानुकूल आकांक्षा शून्य पद प्रयोग अपार्थकम तज्जथा दशदाड़िमानी षट्पुपा परतो बन्ही अधिकरणम इति वाक्योच्चारणम अप्राप्त कालम अवयव विपर्यास वचनम अप्राप्त कालम समय निबंधन विषयीभूत कथाक्रम विपरीत क्रमेणाभिधानम अप्राप्त कालम तज्जथा यो जो धूमवान स स वन्यमान पर्वतो वन्यमान धूमात् तस्मात् तथा तथा चायम इति उदाहरण प्रतिज्ञा हेतु निगमन उपनय क्रमेण अवयवानां कथनम न्यूनम हीनमन्यतमेन अपि अवयवेन न्यूनम यत्किंचिद अवयवेन शून्यस्य न्यायस्य प्रयोगा न्यूनम तज्जथा पर्वतो वन्यमान धूमात् तथा चायम तस्मात् तथा इति अभिधानम अधिकम हेतु उदाहरणाधिकम अधिकम अधिक हेत्वाद्यभिधानम अधिकम तज्जथा पर्वतो वन्यमान धूमात् आलोकात् इत्यभिधानम पुनरुक्तम शब्दार्थयो पुनर्वचनम पुनरुक्तम अन्यत्रानुवादात् अर्थात आपन्यस्य स्वशब्देन पुनरुक्तम पुनः अभिधानम पुनरुक्तम तज्जथा पर्वतो वन्यमान धूमात् पर्वतो वन्यमान धूमात् इत्यभिधानम अनुभाषणम विज्ञातस्य परिषदा त्रि अभिहितस्यापि अप्रत्युच्चारणम अनुभाषणम परिषदा त्रि अभिहितस्यापि अप्रत्युच्चारणम अनुभाषणम अज्ञानम अभिज्ञातम च अज्ञानम परिषदा विज्ञातार्थस्य बाधिना त्रि अभिहितस्यापि अभिज्ञानम अज्ञानम अप्रतिभा उत्तरस्य अप्रतिपत्ति अप्रतिभा उत्तराहरम परोक्तम बुद्ध्वापि उत्तरस्य अस्फूर्ति अप्रतिभा विक्षेपः कार्यव्यासंगात् कथाविच्छेदो विक्षेपः असंभवात् कालांतर कार्यव्यासंगम उद्भाव्य कथाविच्छेदः विक्षेपः तज्जथा वादे आरब्धे शौचार्थम गच्छामि इत्यभिधाय निर्गमनम मतानुज्ञा स्वपक्ष दोषाभ्युपगमात् परपक्ष दोष प्रसंगो मतानुज्ञा स्वपक्ष दोषम अनुधृत्य परपक्ष दोषाभिधानम मतानुज्ञा यथा बाधि प्रयुक्ते शब्दो अनित्यः बाह्येन्द्रियजन्य प्रत्यक्ष विषयत्वात् इत्यनुमाने परेण व्यभिचार दोषापादने कृते सति शब्दो नित्यः अजन्यत्वादिति परोक्तम अनुमानम असिद्धि दोषग्रस्तम इति आपादनम पर्यनुजोज्योपेक्षणम निग्रहस्थान प्राप्तस्य अनिग्रह पर्यनुजोज्योपेक्षणम बाधिना निग्रहस्थाने प्राप्तेपि प्रतिबाधिना निग्रहस्थानानुद्भावनम निरनुजोज्यानुयोगः अनिग्रहस्थाने निग्रहस्थानाभियोगः निरनुजोज्यानुयोगः बाधिनोक्तानुमाने निग्रहस्थानाभावेपि तत्र निग्रहस्थानस्य आपादनम अपसिद्धान्तः सिद्धान्तम अभ्युपेत्य नियमात् कथा प्रसंगो अपसिद्धान्तः कथायां स्वेन साधनीयत्वेन स्वीकृत सिद्धान्तात् प्रत्यवचनम हेत्वाभासश्च जतोक्तः इति सूत्रकारैः पंचमाध्यायस्य द्वितीयान्निके निर्दिष्टम् सभ्य विचारादयः पंचविधा हेत्वाभासा इमे सूत्रे पृथक् निर्दिष्टापि निग्रहस्थानेषु अंतर्भवन्ति तत्र न्यायशास्त्रस्य प्रशस्तिरपि अत्र विद्यते यतो हि अत्र न्यायशास्त्रे षोडश पदार्थानाम् उल्लेखः विद्यते प्रमाणादि भेदात् अर्थात प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय बाद जल्प वितंडा हित्वाभास चल जाति निग्रह स्थान भेदात् षोडश पदार्थः न्यायशास्त्रे अभिमताः सन्ति तेषु षोडश पदार्थेषु
प्रमाणस्यैव प्राथम्यं यतो हि मानाधीना मेय सिद्धि भवति। अतएव प्रमाणस्य महत्वम् अभिप्रेत्य न्यायस्य लक्षणमपि भाष्यकारे इत्थं प्रपञ्चितं। प्रमाणे अर्थपरीक्षणं न्यायः, अर्थात प्रमाणेनैव अर्थस्य परीक्षा भवति। प्रमाणमन्तरात् तु प्रमेयस्य अधिगमैव नास्ति, अतः प्रमाणाधीना एव प्रमेयस्य अधिगमः भवति इति कृत्वा सर्वत्र उच्यते मानाधीना मेय सिद्धिति। इदं च न्यायशास्त्रम् अष्टादश विद्यास्थानेषु अभ्यर्थिततमं विद्यते, यतो हि प्रमाण प्रमेय पदार्थे संशयादि पदार्थानाम् अंतर्भावत्वेपि उपनिषद विद्यातः अस्या न्याय विद्यायाः पृथक्त्व व्यवस्थापनाय संशयादीनां पृथक् निर्वचनं विद्यते खलु न्यायशास्त्रे। एवं च न्यायशास्त्रस्य प्रशस्तिमपि प्रतिपादयति आचार्य कौटिल्यः। प्रदीपः सर्वविद्यानाम् उपाय सर्वकर्मणाम् आश्रय सर्वधर्माणां शाश्वत आन्वीक्षिकी मता। अस्या आन्वीक्षिकी विद्यायाः महत्वं न केवलं न्यायशास्त्रज्ञानं कृते अपितु समेषां शास्त्राणाम् उपकारकं भवति। इयं न्यायविद्या प्रतिपादितं च विद्यते काणादं पाणिनीयं च सर्वशास्त्र उपकारकम्। अतः न्यायशास्त्रे ये पदार्थाः सन्ति तेषां पदार्थानामेव तत्त्वज्ञानमेव अत्यन्तम् आवश्यकं विद्यते। तत्त्वज्ञानेनैव चरमपुरुषार्थस्य अर्थात् धर्मार्थ काम मोक्षाख्य चतुर्विध पुरुषार्थेषु मोक्षस्य यत् चरमरूपत्वं विद्यते तस्य प्राप्ति तत्त्वज्ञानेनैव भवितुम् अर्हति इत्यपि सूत्रकारे निर्दिष्टम्। अक्षपाद दर्शन विवेचनावसरेपि माधवाचार्यै तथा स्वीकृतम्। अतः अत्र तु अस्माभिः कथाया यत् त्रैविध्यं विद्यते बादजल्प वितण्डाभेदेन, तत्र बादकथायाः जल्पकथायाः वितण्डाकथायाश्च भिन्न भिन्न रूपेण भिन्न भिन्न स्वरूपेण अत्र तासां कथात्मिकानां पदार्थानां लक्षणमत्र उपस्थापितं। तदनन्तरं तु हेत्वाभासः ये पंचविधाः सन्ति सभ्य विचार विरुद्ध प्रकरण सम साध्य सम कालातीत भेदेन तेषां हेत्वाभासानाम् अपि स्वरूपमत्र प्रकाशितम्। एवञ्च छलस्य यद् त्रैविध्यं विद्यते वाक्छलं सामान्य छलम् उपचार छलं च इति छलस्य यत् त्रैविध्यं न्यायशास्त्रे प्रतिपादितं विद्यते तेषामपि सूत्र निर्देश पूर्वकं सोदाहरणम् अत्र उपस्थापितम्। एवञ्च यातेः यत् चतुर्विंशति प्रकारकत्वं विद्यते तेषां साधर्म्य वैधर्म्य सम इति भेदेन तासां जातीनां नाम साधर्म्य समाख्या वैधर्म्य समाख्यादि जातीनां स्वरूपम् उदाहरण मुखेन सूत्र मुखेन च अत्र उपस्थापितम्। एवञ्च द्वाविंशति प्रकारकं यत् निग्रह स्थानं भवति तस्य निग्रह स्थानस्य यद् लक्षणं प्रथमाध्यायस्य द्वितीय आन्निके यत् सूत्रकारे विप्रतिपत्ति अप्रतिपत्तिश्च निग्रह स्थानं तत्सूत्र उल्लेख पूर्वकम् अत्र द्वाविंशति प्रकारकं यत् निग्रह स्थानं विद्यते तेषां निग्रह स्थानानामपि स्वरूपं नाम प्रतिज्ञाहानि प्रतिज्ञा संन्यास इत्यादीनां निग्रह स्थानानां सूत्र निर्देश पूर्वकं सोदाहरणम् अत्र व्यवस्थापितम्। एवञ्च न्यायशास्त्रस्यापि यद् वैशिष्ट्यं विद्यते तदपि कौटिल्यमुखाद् यद् उद्घोषणा विद्यते तस्याः कारिकायापि अत्र दिग्दर्शनम् अस्माभिः कृतम्। एवञ्च न्यायशास्त्रे ये षोडश पदार्थाः सन्ति तेषां पूर्वपाठरूपेण प्रमाणादि नवपदार्थानां
अंततः अस्मिन् पाठे अत्र बाधत आरभ्य निग्रहस्थानं यावत् ये सप्तपदार्थाः सन्ति तेषां स्वरूपम् अत्र अस्माभिः यथामति प्रकाशितम्। एतदेव अत्र उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।